वाल्मीकीय रामायणं बालकाण्डं अथ पञ्चत्रिंशः सर्गः। उपाश्य रात्रिशेषं तु शोणाकूले महर्षिभिः निशायां सुप्रभातायां विश्वामित्रोऽभ्यभासत। सुप्रभाता निशाराम पूर्वां संध्या प्रवर्तते, उत्तिष्ठोत्तिष्ठ भद्रं ते गमनायाभिरोचयः। तच्छ्रुत्वा वचनं तस्य कृतप्रौढानिकक्रियः, गमनं रोचयामास वाक्यं चेदमुवाचः। अयं शोणः शुभजलौ गादः पुलिनमण्डितः, कतरेण पथा ब्रह्मन् सन्तरिष्यामहे वयम्। एव मुक्तस्तु रामेण विश्वामित्रो ब्रवीदिदम्, एष पन्था मयोद्दिष्टो येन यान्ति महर्षयः। एव मुक्त्वा महर्षयोः विश्वामित्रेण धीमता, पश्यन्तस्ते प्रयाता वै वनानि विविधानि च। ते गत्वा दूरमध्वानं गतेर्धदिवसे तदा, जाह्नवीं सरितां श्रेष्ठां दद्रे सूर्मुनिसेवितां। तां दृष्ट्वा पुण्यशलिलां हंससारससेवितां, बभूवुर्मुनयः सर्वे मुदितः सह राघवः। तस्यास्तीरे तदा सर्वे चक्रुर्वासपरिग्रहं, ततः स्नात्वा यथान्यायं संतर्य पितृदेवतः। हुत्वा चैवाग्निहोत्राणि प्राश्य चामृतवद्भविः, विविसुर्जाह्नवीतीरे शुभा मुदितमानसः। विश्वामित्रं महात्मानं परिवार्य समन्ततः, विष्ठिताश्च यथान्यायं राघवौचो यथार्हतः। संप्रहृष्टमनारामो विश्वामित्रमथाब्रवीत्, भगवन् श्रोतुमिच्छामि गङ्गां त्रिपथगां नदीं, त्रैलोक्यं कथमाक्रम्य गता नदनदीपतिं। चोदितो रामवाक्येन विश्वामित्रो महामुनिः, वृद्धिं जन्म च गङ्गाया वक्तुमेवोपचक्रमे। शैलेन्द्रो हिमवान् राम धातु नामाकरो महान्, तस्य कन्याद्वयं राम रूपेणा प्रतिमं भुवि। यामेरुदुहिता राम तयोर्माता सुमध्यमा, नाम्ना मेना मनोज्ञा वै पत्नी हिमवतः प्रिया। तस्यां गंगे यमभवज्येष्ठा हिमवतः सुता, उमा नामा द्वितीयाभूत् कन्या तस्यैव राघव। अथ ज्येष्ठां सुराः सर्वे देवकार्यचिकीर्षया, शैलेन्द्रं वरयामासुर्गङ्गां त्रिपथगां नदीं। ददौ धर्मेण हिमवांस्तनयां लोकपावणीं, स्वच्छन्दपथगां गङ्गां त्रैलोक्यहितकाम्यया। प्रतिगृह्य त्रिलोकार्थं त्रैलोको हितकाङ्क्षिणः, गङ्गामादायते गच्छन् कृतार्थेनान्तरात्मना। ये चान्या शैलदुहिता कन्या सीद रघुनन्दन, उग्रं सुव्रतमास्थाय तपस्तेपे तपोधना। उग्रेण तपसा युक्तं तदौ शैलवरः सुतां, रुद्राया प्रतिरूपाय उमां लोकौ नमस्कृतां। एतैते शैलराजस्य सुते लोकौ नमस्कृते, गङ्गा च सरितां श्रेष्ठा उमादेवी च राघव। एतत्ते सर्वमाख्यातं यथा त्रिपथगामिनी, खं गता प्रथमं तात गतिं गतिमतिं वर। सैषा सुरनदी रम्या शैलेन्द्रतनया तदा, सुरलोकं समारूढा विपापा जलवाहिनी। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे पञ्चत्रिंशः सर्गः।